स्थम् पदाम्भोजते जस्फुरदिप्रदेशम् विधीन्द्रादिदेवैः सदा स्तूयमानम् विधीन्द्रादिदेवैः सदा स्तूयमानम् भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवम् समाधिस्थ मूर्तिं भजे ज्ञानदेवम् गदाशङ्खचक्रादिभिर्भाविताङ्गम् चिदानन्द संलक्ष्य नाट्यस्वरूपम् यमाद्यष्टभेदाङ्गयोगप्रवीणम् यमाद्यष्टभेदाङ्गयोगप्रवीणम् समाधिस्थमूर्तिम् समाधिस्थमूर्तिम् <laughs> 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 भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवं <taps> लुलायस्य वक्त्राच्युतिं पाठयन्तम् <taps> प्रतिष्ठानपुर्यासुधि सङ्गसेव्यम् चतुर्वेदतन्त्रेतिहासादिपूर्णम् चतुर्वेदतन्त्रेतिहासादिपूर्णम् समाधिस्थमूर्तिम <laughs> धिं भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवम् समाधिस्थ मूर्तिं भजे ज्ञानदेव सदा पण्ढरीनाथ पादाब्जभृङ्गम् पादा निवृत्तेश्वरानुग्रहात् प्राप्तत्त्वम् महेन्द्रायणी तीरभूमौ वसन्तं महेन्द्रायणी तीरभूमि न्तं समाधिस्थमूर्तिम् समाधिस्थमूर्तिं भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवम् ष्णबिभत् सुसंवादभूतो ऋगीतार्थबोधाय ज्ञानेश्वरी वै कृतिर्निर्मितायेन च प्राकृतोक्त्या कृतिर्निर्मितायेन च प्राकृतोक्त्या ूर्तिं समाधिस्थमूर्तिं भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवम् समाधिस्थमूर्तिं भजे ज्ञानदेवम् ीराभ्याससंयोग सिद्धेर्बलाढ्यो बृहद्व्याघ्रशायी महाञ्चाङ्गदेवः निरीक्षाग्र कुड्यागतं निरीक्षाग्रकुड्यागतं गर्वः समाधिस्थमूर्तिं समाधिस्थमूर्तिं भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवम् चित्तीर्थयात्रामिषेणेति नीत्वा, नीत्वा। स्वसंवेद्यतत्त्वं न जानासि विष्णोः जाना ततः प्रेषितः खे नाम देवः ततः प्रेषितः खेचरन् नाम देव समाधिस्थमोतिं समाधिस्थमोतिं भज ज्ञानदेवं समाधिस्थमोतिं भज ज्ञानदेवम् धि कामो दिवक्त्रम् खलानीशवादापनोदार्ह दीक्षम् खलानिशवादापनोदार्ह दीक्षम् समाधिस्थ मूर्तिम् समाधिस्थ मूर्तिम् भजे ज्ञानदेवम् समाधिस्थमूर्तिं भजे ज्ञानदेवम् स्थम् पदाम्भोजते जस्फुरदिक्प्रदेशम् विधीन्द्रादिदेवैः सदा स्तूयमानम् विधीन्द्रादिदेवैः सदा स्तूयमानम् समाधिस्थमूर्तिम् भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवम् गदाशङ्खचक्रादिभिर्भाविताङ्गम् चिदानन्द संलक्ष्य नाट्यस्वरूपम् यमाद्यष्टभेदाङ्गयोगप्रवीणं यमाद्यष्टभेदाङ्गयोगप्रवीणम् समाधिस्थमूर्तिम् भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवम् लुलायस्य वक्त्राच्युतिं पाठयन्तम् प्रतिष्ठानपुर्यान् सुदी सङ्गसेव्यम् चतुर्वेदतन्त्रेतिहासादिपूर्णम् चतुर्वेदतन्त्रेतिहासादिपूर्णम् समाधिस्थमूर्तिम् धिं भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवं समाधिस्थ मूर्तिं ज्ञान समाधिस्थमूर्तिं भजे ज्ञानदेव सदा पण्ढरीनाथ पादाब्जभूङ्गम् निवृत्तेश्वरानुग्रहात् प्राप्तत्त्वम् महेन्द्रायणी महेन्द्रायणि समाधिस्थमूर्तिम् समाधिस्थमूर्तिं समाधिस्थ भज ज्ञानदेवं समाधिस्थमूर्तिं भज ज्ञानदेवम् ष्णबिभत् सुसंवादभूतो ऋगीतार्थबोधाय ज्ञानेश्वरी वै कृतिर्निर्मितायेन च प्राकृतोक्त्या कृतिर्निर्मितायेन च प्राकृतोक्त्या ूर्तिं समाधिस्थमूर्तिं भजे ज्ञानं समाधिस्थमूर्तिं भजे ज्ञानं समाधिस्थमूर्तिं भजे ज्ञानदेवम् ीराभ्याससंयोगसिद्धेर्बलाढ्यो बृहद्व्याघ्रशायी महाञ्चाङ्गदेवः निरीक्षाग्रकुड्यागतं वीतगर्वः निरीक्षाग्रकुड्यागतं गर्वः समाधिस्थमूर्तिं समाधिस्थमूर्तिं भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवम् समा... चित्तीर्थयात्रामिषेणेति नीत्वा स्वसंवेद्यतत्त्वं न जानासि विष्णोः ततः प्रेषितः खेचरन्नामदेवः ततः प्रेषितः नाम देव समाधिस्थमूर्तिं समाधिस्थमूर्तिं भज ज्ञानदेवं समाधिस्थमूर्तिं भज ज्ञानदेवम् कलाङ्काङ्क तेजोऽधि कामो दिवक्त्रम् ते कामोदिवक्त्रम् खलानीशवादापनोदार्हदीक्षम् खलानीशवादापनोदार्हदीक्षम् समाधिस्थ धिस्थ भजे ज्ञानदेवं समाधिस्थ भजे ज्ञानदेवम् ज स्फुरदिक् प्रदेशम् विधीन्द्रादिदेवैः सदा स्तूयमानम् विधीन्द्रादिदेवैः सदा स्तूयमानम् समाधिस्थ मूर्तिम् mm -hmm. समाधिस्थ भज ज्ञान समा ीस्थमूर्तिं भजे ज्ञानदेवम् यमाद्यष्टभेदाङ्गयोगप्रवीणम् समाधिस्थ मूर्तिं समाधिस्थ मूर्तिं भजे ज्ञानदेवम् समाधिस्थ मूर्तिं भजे ज्ञानदेवम् वक्त्राच्युतिम् पाठयन्तम् प्रतिष्ठानपुर्या सुदी सङ्गसेव्यम् चतुर्वे ेद तन्त्रेतिहासादिपूर्णम् चतुर्वेद तन्त्रेतिहासादिपूर्णम् समाधिस्थमूर्तिम् समाधिस्थ मूर्तिम् भजे ज्ञानदेवम् समाधिस्थमूर्तिं भजे ज्ञानदेवम् े भजे ज्ञानदेवम् सदा पण्ढरीनाथ पादाब्जभूङ्गम् निवृत्तेश्वरानुग्रहात् प्राप्तत्त्वम् महेन्द्रायणी तीरभूमौ भूमौ वसन्तं महेन्द्रायणी तीरभूमौ वसन्तं समाधिस्थमूर्तिं समाधिस्थमूर्तिं भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवम् ष्णबिभत् सुसंवादभूतो ऋगीतार्थबोधाय ज्ञानेश्वरी वै कृतिर्निर्मितायेन च प्राकृतोक्त्या कृतिर्निर्मितायेन च प्राकृतोक्त्या समाधिस्थमूर्तिम् समाधिस्थमूर्तिं भजे समाधिस्थमूर्तिम् भजे समाधिस्थमूर्तिं भजे ज्ञानदेवम्